अभिवादने अहमस्मि नारायणदत्तमिश्रः। अत्र भवतां स्वागतम् एतस्मिन् DD न्यूज़ वार्ताप्रसारणे। अथ प्रमुखाः वार्ताः। केन दलेन सृष्टं स्यात् लोकसभा निर्वाचनात् परं शासनं? मतदानात् पश्चात् निर्णयवेला अस्ति आसन्नप्राया। श्वस्तनीं मतगणना प्रक्रियाम् आधृत्य निर्वाचनायोगेन विहिताः व्यापकप्रबन्धाः। निर्वाचनायोगेन अनुष्ठीयेत सम्बद्धं वार्ताहरसम्मेलनमपि। पश्चिमबङ्गालराज्यस्य बारासात मथुरापुर लोकसभा निर्वाचनक्षेत्रयोः एकैके मतदानकेन्द्रे अद्य पुनरपि अनुष्ठीयेत मतदानम्। एतयोः मतदातृकेन्द्रयोः मतदानं वस्तुतः जून मासिके प्रथमे दिनाङ्के जातमासीत्, परं विपक्षिदलीयाभ्यर्थनायाः पश्चात् जायेत अद्य पुनरपि मतदानम्। UPI इत्येतेन सृष्टः धनव्यवहारक्षेत्रे इतिहासः। प्रायः 20 लक्षकोटिरूप्यकाणां निष्कासनं। मे मासे 14 अर्बुदरूप्यकेभ्यः अपि अधिकराशेः धनव्यवहरणम् अभवत् देशे। भीषणातपक्रमे दिल्ल्यां जलसङ्कटरूपा समस्या जायमाना अस्ति गम्भीरा। दिल्ली प्रशासनं परिदेवनया सह गतवत् शीर्षन्यायालयं प्रति। हिमाचलप्रदेशेन प्रापितस्य जलराशेः निष्कासनाय हरियाणा प्रशासनं स्यात् सन्नद्धम् इत्यस्मिन् विषये वादश्रवणं भवेत् अद्य। तावत् विस्तरेण वार्ताः। पश्चिमबङ्गालराज्यस्य बारासात मथुरापुर लोकसभा निर्वाचनक्षेत्रयोः एकैके मतदानकेन्द्रे अद्य पुनरपि मतदानम् अनुष्ठीयेत। अद्य प्रातः 7:00 सायं 6:00 यावत् मतदानं सङ्कल्पितमस्ति। अवधातव्यम् एतत् यत् अनयोः मतदातृकेन्द्रयोः मतदानं जूनमासिके प्रथमे दिनाङ्के जातमासीत्। प्रधानमंत्री नरेंद्र मोदी ह्यः एकैकशः 7 महत्वपूर्णानि उपवेशनानि अनुष्ठितवान्। अन्योन्यविषयेषु आश्रितानि एतानि उपवेशनानि आसन्, यत्र प्रधानमंत्री अध्यक्षतां वहितवान्। प्रथमम् उपवेशनं तावत् चक्रवातस्थितेः अनन्तरं समीक्षणार्थं प्रधानमन्त्रिणा समाहूतमासीत्, यत्र विशेषतः पूर्वोत्तरदिग्वर्तिराज्यानां स्थितिविषये गहना चर्चा जाता। तदनन्तरं प्रधानमन्त्री देशे अनारतम् अनुभूयमानायाः निदाघलहर्याः स्थितिं समीक्षितुमपि उपवेशनमेकम् आकारितवान्। अन्येषु उपवेशनेषु च जून मासस्य 5मे दिनाङ्के आचरिष्यमाणस्य विश्व पर्यावरण दिवसस्य व्यापकस्तरीयायै सन्नद्धतायै आहूतम् उपवेशनं प्राधान्यं भजते। ततः च 100-दिवसीय कार्यक्रमस्य कार्यसूचीमालक्ष्य अपि प्रधानमन्त्रिणा समीक्षापरम् उपवेशनम् एकं महत्वपूर्णं सम्बोधितम्। कांग्रेस दलाध्यक्षः मल्लिकार्जुन खड़गे ह्यः अपि अनारतं लोकसभासनसम्बद्धैः स्वदलीयैः प्रत्याशिभिः अन्यैः वरिष्ठनेतृभिः च सह अध्यन्तर्जालीयं समुपवेशनं विहितवान्। एतस्मिन् हि समुपवेशने लोकसभा निर्वाचनक्रमे जायमानायाः मतगणनायाः विषये अवधानं प्रदाय वस्तुतः दलगता अग्रिमा रणनीतिः नाम का स्यात् इति चर्चितं जातम्। ध्यानास्पदमस्ति यत् मतदानोत्तरपरिणामानुमानेषु NDA इत्येतस्यै संयुत्यै पुनरपि प्रशासनसङ्घटनस्य अवसरः जनतया प्रदीयमानः एव इति भृशं समाकल्यमानमस्ति अधुना। सत्यपि एवम् NDA इत्येषा संयुतिः तु साम्प्रतमपि 95-200तः अपि अधिकानां लोकसभासनानां विजयाय दृढविश्वासा आलक्ष्यते। भाजपा इत्येतेन दलेन आगामिने कर्णाटक विधान परिषदः द्विवार्षिकनिर्वाचनाय स्वकीयानां 3 प्रत्याशीनां नामानि घोषितानि। CT रवि, N रविकुमार, MG मूले इत्येते हि 3 प्रत्याशिनः इति ज्ञातव्यतथ्यम्। भारतीय जनता पार्टी इत्येतस्य दलस्य केन्द्रीयनिर्वाचनसमित्या एतेषां 3 प्रत्याशिनाम्नां विषये अन्तिमा स्वीकृतिः अपि प्रदत्ता। वस्तुतः कर्णाटक विधानसभायाः सदस्यैः कर्णाटक विधान परिषदः 11 आसनानां निर्वाचनं जून मासस्य 13 दिनाङ्के आयोजयिष्यते इति अवधेयम्।
उच्चतमन्यायालयद्वारा निर्वाचनप्रचाराय विमुक्तः अरविन्द केजरीवालः गतदिने तिहाड़ कारागारे आत्मसमर्पणं कृतवान्। तत्र आत्मसमर्पणस्य अनन्तरम् असौ पुनः न्यायालयसमक्षं नीतः आसीत्। ततः च न्यायालयेन असौ जून मासस्य 5 दिनाङ्कं यावत् न्यायिके निगडने प्रेषितः। अवधेयास्पदम् एतत् यत् मद्यनीतिगतप्रवञ्चनाप्रकरणे दिल्ल्याः मुख्यमन्त्रिणः अरविन्द केजरीवालस्य आंशिकमुक्तिपरायां याचिकायां दिल्लीस्थे न्यायालये वादश्रवणं पूर्णतां गतमासीत्। न्यायालयेन च जून मासस्य 5 दिनाङ्कं यावत् निर्णयः स्वकीयः सुरक्षितः अपि स्थापितः आसीत्। इतः पूर्वं तावत् भाजपा इत्येतस्य दलस्य दिल्ली प्रदेशवर्ती अध्यक्षः वीरेन्द्र सचदेवा इत्यसौ केजरीवालं पुनरपि वाचा प्रहृतवान्। असौ तिहाड़ कारागारे आत्मनः समर्पणात् पूर्वं केजरीवालस्य क्रियाकलापं सर्वं कुत्सितनाट्यमात्रम् इति वर्णितवान्। देशस्य राजधान्यां नवदिल्ल्यां पूर्वापेक्षया उष्णतायां कथञ्चित् अवनतिः अनुभूयमाना, परं तापमानाङ्कनं तावदपि न न्यूनायितम् इति प्रतिभातम्। वस्तुतः वातावरणगते तापमानाङ्कने सत्यामपि न्यूनतायां जनाः सम्प्रति जलाभावग्रस्ताः भूत्वा उच्छ्वासं निःश्वासमेव यथाक्रमं गृह्णन्तः आलक्ष्यन्ते। जलसङ्कटं सम्मुखीकुर्वाणाः जनाः एतेषु दिवसेषु जलाभावस्थित्यां सन्ति। यद्यपि जलसङ्कटकारणात् दिल्ल्याः अनेकेषु क्षेत्रेषु जलप्रापणयानैः यथावश्यकं जलापूर्तिः क्रियमाणा एव, तथापि जलापूर्तिपरा व्यवस्था एषा बहुधा अपर्याप्ता इत्येव समाकल्यते। अत एव आगम्यमानानि आगतानि स्थितानि च जलप्रापणयानानि आलक्ष्य अपि जनाः परस्परं विवदमानाः आक्रमणलीनाः च दृश्यमानाः सन्ति। एतन्मध्ये दिल्ली जलमण्डलेन जलमुद्दिश्य अराजकस्थितिक्रमे दुश्चिन्त्या परं प्राशासनिकी घोषणा एषा कृता अस्ति यत् येषु क्षेत्रेषु वारद्वयं जलं प्राप्यते स्म तेषु क्षेत्रेषु स्थितिभद्रता समवाप्तिं यावत् सम्प्रति तु एकवारमेव जलं प्रापयिष्यते इति। एतदतिरिच्य जलवैयर्थ्यं यथासम्भवं न्यूनायितुमपि 100 सदस्यान्वितं व्यवस्थापकं दलमेकं सङ्घटितमस्ति, यद्दृष्टेः जलवैयर्थ्यप्रकरणे 100 रूप्यकाणां दण्डपरं शुल्कमपि ग्रहीष्यति इति। दक्षिणाफ्रीकादेशे जाते ऐतिहासिके निर्वाचनपरिणामे अफ्रीकन नेशनल कांग्रेस इत्येतत् दलं तत्र संसदि बहुमतं न अवाप्नोत्। ANC इति दलेन 30 वर्षेषु तावत् प्रथमवारं तत्र बहुमतं न अवाप्तम्। एतेन सहैव राष्ट्रपतेः सिरिल रामाफोसा इत्यस्य पुनरपि पदावाप्तेः आकाङ्क्षा ध्वस्ता जाता। प्रायः मतगणना पूर्णप्राया अस्ति, यत्र ANC इत्येतत् दलं केवलं 40% मतम् अवाप्नोत्। विपक्षिदलानि परिणामम् एतं देशाय उत्तमं मन्वते। तेषां हि कथनमस्ति यत् निर्धनतायाः असमानतायाः च अधुना एषः देशः मुक्तः स्यात् इति। समक्षम् आगतानां परिणामानाम् अनुसारेण डेमोक्रेटिक अलायन्स इति मुख्यं विपक्षिदलं 21% मतं प्राप्तवत्। तत्रैव पूर्वराष्ट्रपतेः जैकब जुमा इत्यस्य न्यू MK इत्येतत् दलेन मतप्रतिशतं 14% अवाप्तम् इति। जर्मनी देशस्य दक्षिणभागे जलौघकारणात् महती क्षतिः अभवत्। बवेरिया राज्यस्य मार्कस सोइडर इत्यसौ जलौघप्रभावितक्षेत्रं निरीक्षितवान्। तावत् जर्मनी देशे मन्त्रिपदासीना नैन्सी फेसर इत्येषा जलौघप्रभावितक्षेत्रे कार्यरतानि दलानि प्रति धन्यवादवचांसि प्रकटितवती। संयुक्त राज्य अमेरिका देशे वेस्ट इंडीज इत्यत्र च 20-20 क्रिकेट विश्वचषक प्रतियोगितायाः आरम्भः ह्यः प्रभृति जातः। विश्वचषक प्रतियोगितायाः एतस्याः आद्यस्पर्धायां क्रीडता संयुक्त राज्य अमेरिका दलेन कैनेडा दलं 7 स्तोभैः पराजितम्। स्पर्धारम्भे संयुक्त राज्य अमेरिकीय दलेन पणकं विजित्य प्रथमं कन्दुकक्षेपणाय निर्णीतमासीत्। ततः कैनेडा दलेन विजयार्थं संयुक्त राज्य अमेरिका दलसमक्षं 25 धावनाङ्कानां लक्ष्यं स्थापितम्। स्वक्रमे क्रीडता संयुक्त राज्य अमेरिकीयेन दलेन स्तोभत्रयस्य हानौ एव धावनाङ्कनलक्ष्यम् अर्जितम्। एतस्य दलस्य एरोन जोन्स इत्यसौ 94 धावनाङ्कान् समर्ज्य स्पर्धायां विशेषप्रदर्शनं विहितवान्। तावत् ह्यः एव जातायां द्वितीयायां स्पर्धायां वेस्ट इंडीज दलेन पापुआ न्यूगिनी इत्येतद्देशीयदलं सारल्येन 5 स्तोभैः पराजित्य स्वाभियानम् आरब्धम्। एतद्धि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।